नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य त्रयोविंशतिकथायाः विषये आलोचनां करिष्यामः। एतस्याः त्रयोविंशतिकथायाः शीर्षकस्य नाम भवति क्षमागुणाः एव महागुणाः। अतः आगच्छन्तु विषयारम्भं कुर्मः। महाभारतस्य युद्धं प्रायः समाप्तम् आसीत्। युधि जीविताः पाण्डवसैनिकाः पाण्डवशिबिरे व्यश्राम्यन्। द्रोणस्य पुत्रः अश्वत्थमा पाण्डवानां शिबिरे प्रविश्य अग्निं संस्थापयत्। तत्क्षणे सर्वे सैनिकाः अग्नौ प्राणान् तत्यजुः। द्रौपदी यदा पंच मृतपुत्रान् अपश्यत् तदा तस्याः चक्षुभ्याम् अश्रुधाराः प्रावहन्। सा दुःखेन अधीरा जाता। अर्जुनः द्रौपदीमाश्वासयन्नुवाच त्वं धैर्यं धारय। अश्वत्थमानं त्वत्सम्मुखमानयिष्यामि। त्वं तस्य क्षतमुण्डेन स्नानं करिष्यसि। अर्जुनः अश्वत्थमानं बन्दीकृत्य आनीय द्रौपद्याः सम्मुखम् उपस्थापितवान्। भीमः अश्वत्थमानं दृष्ट्वा मारयितुमुद्यमत्। द्रौपदी अश्रुपूर्णचक्षुभ्यां भीमम् अकथयत् एतं न मारय, त्यज। अहम् अनुभवामि। पुत्रस्य विलापः अतीव दुःखदायकः भवति। यदि एनं त्वं मारयिष्यसि तर्हि माता कुपी अतीव दुःखमनुभविष्यति। सा कुपी मत्सदृशी एका माता भवति खलु। पुत्रस्य मृत्युवार्तां श्रुत्वैव तस्याः मनसि कष्टं भविष्यति। सा कूपी दुःखिता भविष्यति। अपि च कूपी अस्माकं गुरुपत्नी भवति। अतः गुरुपुत्रं न हन्यात् इति शास्त्रवचनम्। अस्मात् एनम् अश्वत्थमानं त्यज इति। एतादृश क्षमतायाः प्रतिमूर्तिः द्रौपदी आसीत्। सा स्वपुत्रहन्तारम् अश्वत्थमानं मुक्तं कारयित्वा क्षमाशीलतायाः परिचयं प्रादात्। अस्मादुच्यते क्षमैका
शान्तिः उत्तमा शिक्षा। क्षमा एव शान्त्याः सर्वश्रेष्ठोपायः भवति। अनेन क्षमागुणेन द्रौपदी अद्य अमरत्वमाप्तवती इति। अद्य एतावत् पर्यन्तं त्रयोविंशतिकथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः चतुर्विंशतिकथायाः विषये वयम् आलोचनां विधास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।